ఓం శ్రీ గురుభ్యో నమః. హరి ఓం. ఓం నమో భగవతే వాసుదేవాయ. ఓం శ్రీకృష్ణాయ పరబ్రహ్మణే నమః. అత శ్రీమన్నారాయణీయం అష్టమం దశకం ప్రళయవర్ణనం జగత్సృష్టిప్రకారవర్ణనం చ. एवं तावत् प्राकृतप्रक्षयान्ते प्रमे कल्पे ह्यादिमे लब्धजन्म ब्रह्मा भूयस्त्वत्त एवाप्यभेदान् सृष्टिं चक्रे पूर्वकल्पोपमाना सोऽयं चतुर्युगसहस्रमिदान्यहानि तावन्मिताश्च रजनीर्बहुशो निनाय निद्रात्यसौ त्वयि निलीय समं स्वसृष्टैः नैमित्तिकप्रलयमाहुरतोऽस्य रात्रिम् अस्मादृशां पुनरहन्मुखकृत्य तुल्याम् सृष्टिं करोत्यनुदिनं स भवत्प्रसादात् प्रभ्राम्हकल्पजनुषां च परायुषात् तु सुप्तप्रबोधनसमाप्तितदा विसृष्टिः पञ्चाशदब्दमधुना स्वमयोर्धरूपम् एकं परार्धमधिवृत्य हि वर्ततेऽसौ तत्रान्त्यरात्रिजनितान् कथयामि भूमन् पश्चाद्दिनावतरणे च भवत् विलासान् दिनावसानेऽथ सरोजयोनिः सुषुप्तिकामस्त्वयि सन्निलिल्ये जगन्ति च त्वज्जठरं समीयुः तदेदमेकार्णवमास विश्वम् तवैव वेशे फणिराजिशेषे जलैकशेषे भुवने स्मशेषे आनन्दसान्द्रानुभवस्वरूपः स्वयोगनिद्रा परिमुद्रितात्मा कालाख्यशक्तिं प्रलयावसाने प्रबोधयेत्यादिशता किलादौ त्वया प्रसुप्तं परिसुप्तशक्तिव्रजेन तत्र किल जीवधाम्ना चतुर्युगानां च सहस्रमेवं त्वयि प्रसुप्ते पुनरद्वितीये कालाख्यशक्तिः प्रथमप्रबुद्धा प्राबोधयत्वां किल विश्वनाथ विबुध्य च त्वं जलगर्भशायिन् विलोक्य लोकान् किलान् प्रलीनान् तेष्वेव सूक्ष्मात्मतया निजान्तस्थितेषु विश्वेषु तदाथ दृष्टिम् ततस्त्वतीयादयिनाभिरन्ध्रात् उदञ्चितं किञ्चन दिव्यपद्मम् निलीननिःशेषपथार्थमाला संक्षेपरूपं मुकुलायमानम् तदेतदम्भोरुहकुड्मलन्ते कलेबरतोयपथे प्ररूढम् बहिर्निरीतं परितः स्फुरद्भिः स्वधामभिर्त्वान्तमलन्य कृन्तत् सम्फुल्लपत्रे नितराविचित्रे तस्मिन् भवद्वीर्यधृते सरोजे सपद्मजन्मा विधिराविरासीत् स्वयं प्रबुद्धा किल वेदराशिः अस्मिन् परात्मन्ननुपात्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः
अनन्तभूमा मम रोगराशिम् निरुन्धिवातालय वास विष्णो। इति श्रीमन्नारायणीये प्रलयवर्णनम् जगत्सृष्टिप्रकारवर्णनम् चेति अष्टमं दशकं समाप्तम्। नारायणाक्किल गुरो भगवन्नमस्ते। नारायणाक्किल गुरो भगवन्नमस्ते। अथ नवमं दशकम् जगत्सृष्टिवर्णनम्। स्थितच्छ कमलोद्भवस्तव हि नाभिपङ्केरुहे कुतः विदिदमम्बुधौदिदमित्यलोक नालोकयन् तदीक्षण कुतूहलात् प्रतिदिशं बिवृद्धाननः चतुर्वदनतामगाद्विकस दष्टदृष्टम्बुजाम्। महार्णवविगूर्णितं कमलमेव तत्केवलं विलोक्य तदुपाश्रयन् तव तनुं तु नालोकयन्। क एष कमलोदरे महति निःसहायोऽह्यहम् कुतस्विविधमम्बुजं समजनीति चिन्तामकात्। अमुष्य हि सरोरुह किमपि कारणं सम्भवेत् इति स्म कृतनिश्चयः स खलु नालरन्ध्रात्मना स योगबलविद्यया समवरूढवान् प्रौढतीः त्वदीयमदिमोहनं न तु कलेबरं दृष्टवान्। ततः सकलनालिका विवरमार्गगो मार्गयन् प्रयस्य शतवत्सरं किमपि नैव सन्तृष्टवान्। निवृत्य कमलोदरे सुखनिषण्णयेगाग्रदीः समाधिफलमाददे पवदनुग्रहैगाग्रही। शतेन परिवत्सरै दृढसमाधिबन्धोल्लसत् प्रबोधविशदीकृत खलु पद्मी सम्भवः अदृष्टचरमद्भुतं तव हि रूपमन्तर्दृशा व्यचष्ट परितुष्टतीर्भुजगभोगभागाश्रयम्। किरीटमुकुटोल्लसत्कटकहारकेयूरयुं मणिस्फुरितमेखलं सुपरिवीतपीताम्बरम् कलाय कुसुमप्रभं खलतलोल्लसत्कौस्तुभं वपुस्तदयि भावये कमलजन्मने दर्शितम्। श्रुतिप्रखरदर्शितप्रचुरवैभव श्रीपते हरे जय जय प्रभो पदमुपैषि दिष्ट्यादृशोः कुरुष्व धियमाशु मे भुवन निर्मितौ कर्मठाम् इति द्रिहिणवर्णित स्वगुणभं हिमा पाहि माम्। लभस्व भुवनत्रयी रचन दक्षतामक्षताम् गृहाण मदनुग्रहं कुरु तपस्य भूयो विधे। भवत्वकिल शातनीमयी च भक्तिरत्युत्कटे उदीर्य किरमाधदा मुदितचेतसौ वेदसम्। शतं कृततपस्ततः स खलु दिव्यसंवत्सरान् अवाप्य च तपो बलं मदिबलं च पूर्वाधिकम्। उदीक्ष्य किल कम्पितं पयसि पङ्कजौ वायुना भवद्बलविजृम्भितः पवनपादसीपीतवान्। तवैव कृपया पुनः सरसिजेन तेनैव सह
प्रकल्प्य भुवनत्रयीं प्रववृते प्रजा निर्मितौ तथाविध कृपा भरो गुरु मरुत्पुराधीश्वर त्वमाहु परिपाहि मां गुरुदयोक्षितैरीक्षितैः इति श्रीमन्नारायणीये जगत्सृष्टिवर्णनं नाम नवमं दशकं समाप्तम् नारायणाखिल गुरो भगवन् नमस्ते नारायणाखिल गुरो भगवन् नमस्ते अथ दशमं दशकं सृष्टिवैविध्यवर्णनम् वैकुण्ठवर्धितभवत्प्रसादात् अम्भोजयोनिरस्पृजत् किल जीवदेहान् तास्नूनि पूरुकमयानि तथातिरश्चाम् जातिं मनुष्यनिवहानपि देवभेदान् मिथ्याग्रहास्मि मतिरागविकोप भीतिः अज्ञानवृत्तिमिति पञ्चविधां ससृष्ट्वा उद्धामतामसपदार्थविधानदूनः तेने त्वदीयचरणस्मरणौ विशुद्ध्यै तावत् ससर्ज मनसा सनकं सनन्दम् भूयः सनातनमुनिं च सनत्कुमारम् ते सृष्टिकर्मणि तु तेन नियुज्यमानाः त्वत्पादभक्तिरसिगा जगृहूर्णवाणीम् तावत् प्रकोपमुदितं प्रतिरुन्धतोऽस्य भ्रूमध्यतो जनिमृढो भवदेगदेशः नामानि मे कुरु पतानि च विरिञ्चेत्यादौ रुरोद किल तेन सरुद्रनामा एकादशाक्वयत्तया च विभिन्नरूपम् रुद्रौ विदाय दयिता वनिताश्च दत्त्वा तावन्त्यतत्त च पदानि भवत्प्रणुन्नः प्राह प्रजाविरचनाय च सादरन्तम् रुद्राभिसृष्टभयदाकृतिरुद्रशङ्खसम्पूर्यमाण भुवनत्रयभीतचेताः मामा प्रजासृज तपश्चरमङ्गलाद्येष्या चष्टदं कमलपूर्भवदीरितात्मा तस्यात सर्गरसिकस्य मरीचिरत्रिः तत्राङ्गिरा क्रतुमुनिः पुलः पुलस्त्यः अङ्गादजायत भृगुश्च वसिष्ठदक्षौ श्रीनारदश्च भगवन् भवदङ्घ्रिदाशः धर्माधिकानभिसृजन्नथ कर्दमञ्च वाणिविधाय विधिरङ्गज सङ्कुलोऽभूत् त्वद्बोधितैः सनकदक्षमुखैस्तनूजैः उद्बोधितश्च विरराम तमो विमुञ्चन् वेदान् पुराणनिवहानपि सर्वविद्याः कुर्वन् निजानन गणाश्चतुराननोऽसौ पुत्रेषु तेषु विनिधाय सर्गवृद्धिम् अप्राणुवं स्वपदाम्बुजमाश्रितोऽभूत् जानन्नुपायमथ देहमजो विभज्य त्रिपुंसभावमभजन्मनुतत्त्वधूप्याम् ताप्यां च मानुषकुलानि विवर्धयन् त्वं गोविन्द मारुतपुरेश निरन्दिरोगान्
इति श्रीमन्नारायणीये सृष्टिवैविध्यवर्णनं नाम दशमं दशकं समाप्तम्। नारायणाखिल गुरो भगवन् नमस्ते। नारायणाखिल गुरो भगवन् नमस्ते। अथ एकादशं दशकम् सनकादीना वैकुण्ठप्रवेशवर्णनम् जय विजय शापवर्णनम् हिरण्यकशिपु हिरण्याक्षोत्पत्तिवर्णनम् च क्रमेण सर्गे परिवर्धमाने कदापि दिव्या सनकादयस्ते भवद्विलोकाय विकुण्ठलोकम् प्रपेदिरे मारुतमन्दिरेश मनोज्ञनैः श्रेयसः काननाद्यैः अनेकवापी मणिमन्दिरैश्च अनोपमन्तं भवतो निकेतं मुनीश्वरः प्रापुरतीतकक्ष्याः भवद्दितृक्षन् भवनौ विविक्षुन् त्वास्थौ जयस्तान् विजयोऽप्यरुन्धा तेषां च चित्ते पतमापकोपः सर्वं भवत्प्रेरणयैव भूमन् वैकुण्ठलोकानुचितप्रचेष्टौ कष्टौ युवान् दैत्यगतिं भजेतम् इति प्रशप्तौ भवतास्य यौथौ हरिस्मृतिर्नोस्त्विति नेमतुस्तान् तदेतदाज्ञाय भवानवाप्तः सहैव लक्ष्म्या बहिरम्बुजाक्ष खगेश्वरां सार्पितचारुबाहुः आनन्दयं तानभिराममूर्त्या प्रसाद्य कीर्भिस्तुवतो मुनीन्द्रान् अनन्यनाथावत पार्षदौ तौ सम्रम्भयोगेन भवैस्त्रिभिर्माम् उपेतमित्यात कृपण्यगादीः त्वदीयप्रत्यावथ काश्यपार्थौ तुरारीरा उदितौ दितौ त्वौ सन्ध्या समुत्पादनकष्टचेष्टौ यमौ च लोकस्य यमाविवान्यौ हिरण्यपूर्वः कशिपुः किलैकः परो हिरण्याक्ष इति प्रतीतः उभौ भवन्नाथमशेषलोकम् वृषाण्यरुन्दान् निजवासनान्धौ तयोर्हिरण्याक्ष महासुरेन्द्रः रणाय तावन्ननवाप्तवैरी भवत्प्रियाक्ष्मां सलिले निमज्ज चचार गर्वाद्विनदन् गदावान् ततो जलेशात् सदृशं भवन्तं निशम्य भभ्राम गवेक्षयं त्वाम् भक्तैकदृश्यः स कृपानिधे त्वं निरुन्धिलोकान् मरुदालयेश इति श्रीमन्नारायणीये सनकादीना वैकुण्ठप्रवेशवर्णनम् जय विजय शापवर्णनम् हिरण्यकशिपु हिरण्याक्षोत्पत्तिवर्णनं चेति एकादशं दशकं समाप्तम् नारायणाखिल गुरो भगवन् नमस्ते नारायणाखिल गुरो भगवन् नमस्ते अथ द्वादशं दशकम् वराहावतारवर्णनम् भूम्युद्धरणवर्णनं च स्वायम्भुवो मनुरथो जनसर्गशीलः दृष्ट्वा महीमसमये सलिले निमग्नाम् स्रष्टारमापशरणं भवदङ्घ्रिसेवा
तुष्टाशयं मुनिजनैः सह सत्यलोके कष्टं प्रजा सृजति मय्यवनिर्निमग्न स्थानं सरोज भव कल्पय तत्प्रजानाम् इत्येवमेष गदितो मनुना स्वयंभूः अम्बोरुहाक्ष तव पादयुगव्यचिन्तेत् हा हा विभो जलमहन्यपिबं पुरस्तात् अद्यापि मज्जति मही किमहं करोमि इत्थं त्वदङ्घ्रियुगलं शरणय्यतोऽस्य नासापुटात् समभव शिशुकोलरूपी अङ्गुष्ठमात्र वपुरुत्पतितः पुरस्तात् भूयोऽथ कुम्भिः सदृशं समजृम्भतास्त्वम् अभ्रे तदाविदमुदीक्ष्य भवन्तमुच्चैः विस्मेरथा विधिरगात् सह सुनोभिः स्वैः कोऽसावचिन्त्य महिमा कितिरुत्थितो मे नासापुटात् किमु भवेदजिदस्य माया इत्थौ विचिन्तयदिदातरिशैलमात्रः सद्यो भवन् किल जगज्जितघोरघोरम् तन्ते निनादमुपकर्ण्य जनस्तपस्थाः सत्यस्थिताश्च मुनयो नुनुवुर्भवन्तम् तत्स्तोत्रहर्षुलमनः परिणद्य भूयः तोयाशयौ विपुलमूर्तिरवातरस्त्वम् ऊर्ध्वप्रसारि परिधूम्रविधूतरोमा प्रोक्षिप्तवालधिरवाङ्मुखघोरघोणः दूर्नप्रदीर्न जलदः परिपूर्णदक्ष्णा स्तोतॄन्मुनीन् शिशिरयन्नवतेरिथत्वम् अन्तर्जलन् तदनु सङ्कुलनक्रचक्रम् भ्राम्यतिमिं किल गुलं कलुषोर्मिमालम् आविश्य भीषणरवेन रसातलस्तान् आकम्पयन् वसुमतीमगवेशयस्त्वम् दृष्ट्वाथ दैत्यहतकेन रसातलान्ते सौवे स्थितान् झटिति कूटकिटिर्विभो त्वम् आपातुकानविकणय्य सुरारिखेटान् दंशाकुरेण वसुता मददासलीलम् अभ्युत्तरन्नथ दरान्तसनाग्रलग्नमुक्ताङ्कुराङ्कित इवाधिकपीवरात्मा उद्धूतघोरसलिलाज्जलतेरुतञ्जन् क्रीडावराहवपुरीश्वरः पाहि रोगात् इति श्रीमन्नारायणीये वराहावतारवर्णनम् भूम्युद्धरणवर्णनं चेति द्वादशं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ त्रयोदशं दशकम् हिरण्याक्षवधवर्णनम् हिरण्याक्षं तावद्वरद भवतन्वेषणपरम् चरन्तं सावर्ते पयसि निजजङ्घा परिमिते भवद्भक्तो गत्वा कपटपडुदीर्नारदमुनिः शनैरुचे नन्दन् धनुजमपि निन्दं स्तव बलम् समायावी विष्णुर्हरति भवतीया वसुमती प्रभो कष्टं कष्टं
किमिदमिति तेनाभिगदितः नदन् क्वासौ क्वासा विदिशमुनिना दर्शितपथः भवन्तं सम्प्रापद्धरणिधर मुद्यन्तमुदगात् अहो आरुण्योऽयं मृग इति हसन्तं बहुतरैः दुरुक्तैर्विद्यन्तन् दिदिसुतमवज्ञाय भगवन् महीन् दृष्ट्वा दंशा शिरसि चकितां स्वेन महसा पयोधावाधाय प्रसभमुदयुङ्क्तामृधविधौ गदापाणौ दैत्ये त्वमपि हि गृहीतोन्नतगतः नियुद्धेन क्रीडन् घटघरवोद्गुष्टवियथा प्रणालोकौत्सुक्यान् मिलति सुरसङ्गे धृतममुम् निरुन्ध्य सन्ध्यातः प्रथममिति धात्रा जगदिशे गदोन्मर्दे तस्मिन् स्तव खलु गतायां धितिवः गदाघातात् भूमौ झटिति पतितायामहह भोः मृतस्मेरास्यस्त्वन् धनुजकुलनिर्मूलनचनम् महाचक्रं स्मृत्वा खरभुवि तदा नोरुरुचिषे ततः शूलङ्काल प्रतिमऋषि दैत्ये विसृजति त्वयि चिन्तत्येन करकलितचक्रप्रहरणात् समारुष्टो मुष्ट्या स खलु विदुतं त्वां समधनोत् गलन्माये माया त्वयि किल जगन्मोहनकरीः भवच्चक्रज्योतिष्कनलवनिपतेन विधुते ततो मायाचक्रे विततगणरोषाणमनसम् गरिष्ठाभिर्मुष्टिप्रकृतिरभिघ्नन्दमसुरम् स्वपादङ्गुष्ठेन श्रवणपदमूले निरवधिः महाकायस्तोऽयं तव चरणपादप्रमथितः गलद्रक्तो वक्त्रात् अपततृषिभिश्लाघितहतिः तदा त्वामुद्धाम प्रमदभरविद्योतिहृदयाः मुनीन्द्रसान्द्राभिस्तुतिभिरवन् सुधिभिरनुवन्नद्वरथनुम् त्वचिच्छन्दो रोमस्वपि कुशगणश्चक्षुषि कृतम् चतुर्होतारोऽङ्घ्रौ सृगपि वदने चोदरयिडा ग्रहाजिह्वायां ते परपुरुषकर्णेश चमसाः विभो सोमो वीर्यौ वरदगलदेशेऽप्युपसदः मुनीन्द्रैरित्यादिस्तवनमुखरैर्मोदितमनाः महीयस्या मूर्त्या विमलतरकीर्त्या च विलसन् स्वदिष्ण्यं सम्प्राप्तः सुखरसविहारी मधुरिपो निरुन्ध्यारोगं मे सकलमपि वातालयपदे इति श्रीमन्नारायणीये हिरण्याक्षवधवर्णनं नाम त्रयोदशं दशकं समाप्तम् नारायणाखिल गुरो भगवन् नमस्ते नारायणाखिल गुरो भगवन् नमस्ते अथ
चतुर्दशं दशकं कपिलोपाख्यानम् समनुस्मृततावकाङ्घ्रियुग्मः समनुपङ्कजसम्भवाङ्गजन्म निजमन्तरमन्तरायहीनं चरितं ते कथयन् सुखन्निनाय समये खलु तत्र कर्दमाद्यः गृहिणच्छाय भवस्तदीयवाच धृतसर्गरसो निसर्गरम्यं भगवं स्वामयुतं समाशिषेवे गरुडोपरि कालमेघगम्रं विलसत्केलिसरोजपाणिपद्मम् हसितोल्लसिताननविभो त्वं वपुराविष्पुरुषे स्म कर्दमाय स्तुवते पुलकावृताय तस्मै मनुपुत्रीं दयितां न वापि पुत्रीः कपिलं च सुतं स्वमेव पश्चात् स्वगतिं चाप्यनुगृह्य निर्गतो भूः समनुष्यतरूपया महिष्या गुणवत्या सुतया च देवहूत्या भवदीरितनारदोपदिष्टः समगात्कर्दममागधि प्रतीक्षम् मनुनोपहृतां च देवहूतिं तरुणीरत्नमवाप्य कर्दमोऽसौ भवदर्चननिवृतोऽपि तस्यां दृढशुश्रूषणया दधौ प्रसादम् स पुनस्त्वदुपासनप्रभावात् दयिता कामकृते कृते विमाने वनिताकुलसङ्कुलो नवात्मा व्यहरद्देव पदेषु देवहूत्या शतवर्षमथ व्यतीत्य सोऽयं नवकन्या समवाप्य धन्यरूपाः वनयानसमुद्यतोऽपि कान्त हितकृत्वज्जननोत्सुकोऽन्यवासीत् निजभर्तृगिरा भवन्निषेवा निरतायामथ देवदेवहूत्याम् कपिलस्त्वमजायथा जनानां प्रतयिष्यन् परमात्मतत्त्वविद्याम् वनमेयुषि कर्दमे प्रसन्ने मत सर्वस्वमुपादिशन् जनन्यै कपिलात्मकवायुमन्दिरेश त्वरिदं त्वं परिपाहि मां गतौगात् इति श्रीमन्नारायणीये कपिलोपाख्यानं नाम चतुर्दशं दशकं समाप्तम् नारायणाखिल गुरो भगवन् नमस्ते नारायणाखिल गुरो भगवन् नमस्ते अथ पञ्चदशं दशकम् कपिलोपदेशः मतिरिह गुणसक्ता बन्धकृत्तेष्वसक्ता त्वमृतकृतुपरुन्दे भक्तियोगस्तु सक्तिम् महतनुगमलभ्या भक्तिरेवात्र साध्या कपिलतनुरिति त्वं देवहूत्यै न्यगादीः प्रकृतिमहदहङ्काराच्च मात्राच्च भूतान्यपि हृदभिदसाक्षी पूरुषः पञ्चविंशः इति विदितविभागो मुच्यते शौ प्रकृत्या कपिलतनुरिति त्वं देवहूत्यै न्यगादीः प्रकृतिगतगुणौघैर्नाज्यते पूरुषोऽयं यदि तु सजति तस्यां तद्गुणस्थं भजेरन् मदनुभजन तत्त्वालोचनैः साप्यपेयात्
कपिलतनुरिति त्वं देवहूत्यै न्यगादीः विमलमतिरुपात्तैरासनात्यैर्मदङ्गम् गरुडसमधिरूढं दिव्यभूषायुधाङ्गम् रुचितुलिततमालं शीलयेतानुवेलम् कपिलतनुरिति त्वं देवहूत्यै न्यगादीः मम गुणगणलीला कर्णनैकीर्तनाद्यैः मयि सुरसरिदोघ प्रज्ञचित्तानुवृत्तिः भवति परमभक्तिः सा हि मृत्योर्विजेत्री कपिलतनुरिति त्वं देवहूत्यै न्यगादीः अहह बहुलहिंसा सञ्चितार्थैः कुटुम्बम् प्रतिदिनमनुपुष्णन् त्रिजितो बाललाली विशदिः गृहसक्तो यातनमय्यभक्तः कपिलतनुरिति त्वं देवहूत्यै न्यगादीः युवति जठरखिन्नो जातबोधोऽप्यकाण्डे प्रसवगलितबोधः पीठयोल्लङ्घ्य बाल्यम् पुनरपि बत मुख्य एव तारुण्यकाले कपिलतनुरिति त्वं देवहूत्यै न्यगादीः पितृसुरगणयाजी धार्मिको यो गृहस्थः स च निपतति काले दक्षिणाद्वोपगामी मयि निहितमकामं कर्णदूधः पदार्थम् कपिलतनुरिति त्वं देवहूत्यै न्यगादीः इति सुविदितवेद्यान् देवहि देवहूतिम् कृतनुतिमनुगृह्य त्वं गतो योगिसङ्घैः विमलमतिरथासौ भक्तियोगेन मुक्ता त्वमपि जनहितार्थौ वर्तसे प्रागुदीच्याम् परम किमु बहुत्या त्वत्पदाम्भोजभक्तिम् सकलभयविनेत्री सर्वकामोपनेत्रीम् वदसि खलु दृढं त्वं तद्विधूयामयान्मे गुरुपवनपुरेश त्वय्युपाधत्वभक्तिम् इति श्रीमन्नारायणीये कपिलोपदेशं नाम पञ्चदशं दशकं समाप्तम् नारायणाखिल गुरो भगवन् नमस्ते नारायणाखिल गुरो भगवन् नमस्ते।